हनुमान् मकुटाभिषेकम्। श्रुत्वा हनुमतो वाक्यं यथावदभिभाषितं रामः प्रीतिसमायुक्तो वाक्यमुत्तरमब्रवीत्। कृतं हनुमता कार्यं सुमहत्भुवि दुष्करम् मनसाभियतन्त्येन न शक्यं धरणीतले। न हि तं परिपश्यामि यस्तरेतमहोदतिम् अन्यत्र गरुडात् वायोः अन्यत्र च हनूमतः। भृत्यकार्यं हनुमता सुग्रीवस्य कृतं महत् एवं विधाय स्वबलं सदृशं विक्रमस्य च। यो हि भृत्यो नियुक्तः सन् भर्ता कर्मणि दुष्करे कुर्यात् अनुरागेण तमाहुः पुरुषोत्तमम्। भृत्यस्तु यः परं कार्यं न कुर्यात् नृपदे प्रियम् भृत्यो युक्तः समर्थश्च तमाहुर्मध्यमं नरम्। नियुक्तो नृपदे कार्यं न कुर्यात्यसमाहितः भृत्यो युक्तः समर्थश्च तमाहुः पुरुषाधमम्। अहं च रघुवंशश्च लक्ष्मणश्च महाबलः वैदेह्यादर्शनेनात्य धर्मदः परिरक्षिताः। इदं तु मम दीनस्य मनो भूयः प्रकर्षति यतिहास्य प्रियाख्यातुः न कुर्मि सदृशं प्रियम्। एष सर्वस्वभूतस्तु परिष्वङ्गो हनूमतः मया कालमिमं प्राप्य दत्तश्चास्तु महात्मनः। इत्युक्त्वा प्रीतिहृष्टाङ्गो रामस्तं परिषस्वजे हनूमन्तं महात्मानं कृतकार्यम् उपागतम्।